ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुर्प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महजसाः महर्षिः कपिलाचार्यो लोकचारी सुरहरिः आत्मा च जीवपालश्च शूरः संसारपालकः एको नेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परो हरिः पद्महस्तो देवपालो दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथः प्रीतिदश्च सर्वदेवा प्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः सरस्वती गुणाधारः शिवशः श्रीदयानिधिः प्रजापतिः भृगुपति भार्गवो नीलसुन्दरः योगमाया गुणारूपो जगज्योनीश्वरो हरिः आदित्यः प्रलयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जलस्थितः ब्रह्मविष्णुदृष्टिपालः परमो मृतदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्युगपतिर्भवः
पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथ